ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। अथ पञ्चदशोऽध्यायः। अथ पञ्चदशोऽध्यायः। अथ पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। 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 श्रीभगवानुवाच श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् ऊर्ध्वमूलमधः शाखम् ऊर्ध्वमूलमधः शाखम् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। अश्वत्थं प्राहुरव्ययम् अश्वत्थं प्राहुरव्ययम् अश्वत्थं प्राहुरव्ययम् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् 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 छन्दांसि यस्य पर्णानि छन्दांसि यस्य पर्णानि छन्दांसि यस्य पर्णानि छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित् यस्तं वेद स वेदवित् यस्तं वेद स वेदवित् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् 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 ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्।